श्रीमद्भागवते महापुराणे पंचमस्कन्धे अथ पंचमोऽध्यायः। ऋषभ उवाच नायं देहो देहभाजां नृलोके कष्टान् कामानर्हते विड्भुजां ये तपो दिव्यं पुत्रकायेन सत्वं शुद्धेद्यस्माद् ब्रह्मसौख्यं त्वनन्तं महत्सेवां द्वारमाहुर्विमुक्तेः तमोद्वारं योषितां सङ्गिसङ्गं महान्तस्ते समचित्ताः प्रशान्ता विमन्यवः सुहृदः साधवो ये वामयीशे कृतसौहृदार्था जनेषु देहं भरवार्तिकेषु गृहेषु जायात्मजरातिमत्सु न प्रीतियुक्ता यावदर्थाश्च लोके नूनं प्रमत्तः कुरुते विकर्म यदिन्द्रियप्रीतय आपृणोति न साधु मन्ये यत आत्मनोऽयम् असन्नपि क्लेशद आसदेहः पराभवस्तावदबोधजातो यावन्न जिज्ञासत आत्मतत्त्वं यावत्क्रियास्तावदिदं मनो वै कर्मात्मकं येन शरीरबन्धः एवं मनः कर्मवशं प्रयुङ्क्ते अविद्ययात्मन्युपधीयमाने प्रीतिर्न यावन्मयि वासुदेवे न मुच्यते देहयोगेन तावत् यदा न पश्यत्य यथा गुणेहां स्वार्थे प्रमत्तः सहसा विपश्चिते गतस्मृतिर्विन्दति तत्र तापान् आसाद्य मैथुन्यमगारमज्ञः पुंसस्त्रिया मिथुनी भावमेतं तयोर्मिथो हृदयग्रन्थिमाहुः अतो गृहक्षेत्रसुताप्तवित्तैः जनस्य मोहोऽयमहं ममेति यदा मनो हृदयग्रन्थिरस्य कर्मानुबद्धो दृढ आश्रथेत तदा जनः सम्परिवर्तते स्मात् मुक्तः परं यात्यतिहाय हेतुम् हंसे गुरौ मयि भक्त्यानुवृत्त्या वितृष्णया द्वन्द्वतितिक्षया च सर्वत्र जन्तोर्व्यसनावगत्या जिज्ञासया तपसेहानिवृत्त्या मत्कर्मभिर्मत्कथया च नित्यं मद्देवसङ्गात् गुणकीर्तनान्मे निर्वैरसाम्योपशमेन पुत्रा जिहासया देहगेहात्मबुद्धेः अध्यात्मयोगेन विविक्तसेवया प्राणेन्द्रियात्माभिजयेन सध्र्यगे सच्छ्रद्धया ब्रह्मचर्येण शश्वते असम्प्रमादेन यमेन वाचा सर्वत्र मद्भावविचक्षणेन ज्ञानेन विज्ञानविराजितेन योगेन धृत्युद्यमसत्त्वयुक्तो लिङ्गं व्यपोहेत्कुशलोऽहमाख्यम् कर्माशयं हृदयग्रन्थिबन्धम् अविद्यया साधितमप्रमत्तः अनेन योगेन यथोपदेशं सम्यग्व्यपोह्यो परमेतयोगात् पुत्रांश्च शिष्यांश्च नृपो गुरुर्वा मल्लोककामो मदनुग्रहार्थः इत्थं विमन्युरनुशिष्या तदज्ञाने न योजयेत्कर्मसु कर्ममूढान् कं योजयन्मनुजोऽर्थं लभेत निपातयन्नष्टदृशं हि गर्ते लोकस्वयं श्रेयसि नष्टदृष्टिः योऽर्थान् समीहेत निकामकामः अन्योन्यवैरः सुखलेशहेतोः अनन्तदुःखं च न वेदमूढः कस्तं स्वयं तदभिज्ञो विपश्चिते अविद्यायामन्तरे वर्तमानं दृष्ट्वा पुनस्तं सघृणः कुबुद्धे प्रयोजयेदुत्पथगं यथान्धं गुरुर्न स स्यात् स्वजनो न स स्यात् पिता न स स्यात् जननी न सा स्यात् दैवं न तत्स्यान्न पतिश्च स स्यात् न मोचयेद्यः समुपेतमृत्युम् इदं शरीरं मम दुर्विभाव्यं सत्वं हि मे हृदयं यत्र धर्मः पृष्ठे कृतो मे यदधर्म आरात् अतो हि मामृषभं प्राहुरार्याः तस्माद्भवन्तो हृदयेन जाताः सर्वे महीयां सममुंसनाभम् अकृष्टबुद्ध्या भरतं भजध्वं शुश्रूषणं तत्भरणं प्रजानां भूतेषु वीरुभ्य उदुत्तमाये सरीसृपास्तेषु सबोधनिष्ठाः
ततो मनुष्याः प्रमथास्ततोऽपि गन्धर्वसिद्धा विबुधानुगाये देवासुरेभ्यो मघवत्प्रधाना दक्षादयो ब्रह्मसुतास्तु तेषां भवः परस्सोऽथ विरिञ्च वीर्यः समत्परोऽहं द्विजदेवदेवः न ब्राह्मणैस्तुलये भूतमन्यते पश्यामि विप्राः किमतः परन्तो यस्मिन्नृभिः प्रहुतं श्रद्धयाहम् अश्नामि कामं न तथाग्निहोत्रे धृता तनूरुषति मे पुराणी येनेह सत्वं परमं पवित्रं शमोदमः सत्यमनुग्रहश्च तपस्तितिक्षानुभवश्च यत्र मत्तोऽप्यनन्तात् परतः परस्मात् स्वर्गापवर्गाधिपतेर्न किञ्चित् येषां किमु स्यादितरेण तेषाम् अकिञ्चनानां मयि भक्तिभाजां सर्वाणि मध्यष्ण्यतया भवद्भिः चराणि भूतानि सुताध्रुवाणि सम्भावितव्यानि पदे पदे वो विविक्तदृग्भिस्तदुहार्हणं मे मनोवचो दृक्करणे हि तस्य साक्षात्कृतं मे परिबर्हणं हि विना पुमान् येन महाविमोहात् कृतान्तपाषाण्ण विमोक्तुमीशेत्। श्रीशुक उवाच एवमनुषा स्यात्मजान् स्वयमनुशिष्टानपि लोकानुशासनार्थं महानुभावः परमसुहृद्भगवान् ऋषभापदेश उपशमशीलानाम् उपरतकर्मणां महामुनीनां भक्तिज्ञानवैराग्यलक्षणं पारमहंस्यधर्ममुपशिक्षमाणः स्वतनयशतज्येष्ठं परमभागवतं भगवज्जनपरायणं भरतं धरणिपालनायाभिषिच्य स्वयं भवन एव उर्वरितशरीरमात्रपरिग्रह उन्मत्त इव गगनपरिधानः प्रकीर्णकेश आत्मन्यारोपित आहवनीयो ब्रह्मावर्तात् प्रवव्राज जडान्धमूकबधिरपिशाचोन्मादकवत् अवधूतवेषोऽभिभाष्यमानोऽपि जनानां गृहीतमौनव्रतः तूष्णि बभूव तत्र पुरग्रामाकरखेटवाटखर्वटशिबिरव्रजघोषसार्थगिरिवनाश्रमादिषु अनुपथमवनिचरापथदैः परिभूयमानो मक्षिकाभिरिव वनगजः तर्जनताडन अवमेहनष्ठीवनग्रावशकृद्रजः प्रक्षेप पूतिवातदुरुक्तैः तदविगणयन्नेव असत्संस्थान एतस्मिन् देहोपलक्षणे सदपदेश उभयानुभवस्वरूपेण स्वमहिमावस्थानेन असमारोपित अहं ममाभिमानत्वात् अविखण्डितमनाः पृथिवीमेकचरः परिबभ्राम अतिसुकुमारकरचरणोरस्थलविपुलबाह्वं सगलवदनादि अवयवविन्यासः प्रकृतिसुन्दरस्वभावहाससुमुखो नवनलिनदलायमानशिशिरतारारुणायतनयनरुचिरः सदृशसुभगकपोलकर्णकण्ठनासो विगूढस्मितवदनमहोत्सवेन पुरवनितानां मनसि कुसुमशरासनम् उपदधानः परागवलम्बमानकुटिलजटिलकपिश केशभूरिभारो अवधूतमलिननिजशरीरेण ग्रहगृहीत इव अदृश्यत। यर्हि वावस भगवान् लोकमिमं योगस्याद्धा प्रतीपमिवाचक्षाणः तत्प्रतिक्रिया कर्मबीभत्सितमिति व्रतमाजगरमास्थितः शयान एव अश्नाति पिबति खादति अवमेहति हदति स्म चेष्टमान उच्चरित आदिग्धोद्देशः तस्य यः पुरीषसुरभिसौगन्ध्यवायुस्तं देशं दशयोजनं समन्तात् सुरभिं चकार एवं गोमृगकाकचर्यया व्रजन् तिष्ठन् आसीनः शयानः काकमृगगोचरितः पिबति खादति अवमेहति स्म इति नानायोगचर्याचरणो भगवान् कैवल्यपतिः ऋषभो अविरतपरममहानन्दानुभव आत्मनि सर्वेषां भूतानामात्मभूते भगवति वासुदेव आत्मनो अव्यवधान अनन्तरोदरभावेन सिद्धसमस्तार्थपरिपूर्णो योगैश्वर्याणि
वैहायसमनोजव अन्तर्धानपरकाय प्रवेशदूरग्रहणादीनि यदृच्छयोपगतानि नाञ्जसा नृप हृदयेनाभ्यनन्दत्। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पंचमस्कन्धे पंचमोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।